पूर्वापरात्रिसञ्चार चराचर विकासका। उत्तिष्ठ लोक कल्याण सूर्यनारायण प्रभो। सप्ताश्वरश्मिरथ सन्तत लोकचार। श्रीद्वादशात्मकमनीय त्रिमूर्तिरूपा। सन्ध्यात्रयार्चित वरेण्य दिवाकरेश। श्रीसूर्यदेव भगवन् कुरु सुप्रभातम्। अज्ञानगाढतमसः पटलम् विदार्य। ज्ञानातपेन परिपोषयसीह लोकम्। आरोग्यभाग्यमपि सम्प्रददासि भानो। श्रीसूर्यदेव भगवन् कुरु सुप्रभातम्। छायापते सकलमानवकर्म साक्षिन्। सिंहाक्षरास्यधिपपाप विनाशकारिन्। पीडोपशान्तिकर पावन।